भाषा विश्वस्य प्राचीनतमा परिष्कृता च भाषा अस्ति। भारतस्य अमूल्यनिधि सम्पोषिकायाः संस्कृतभाषायाः अध्ययनाय अस्माभिः अवश्यं प्रयत्नः विधेयः इति धिया संस्कृतजगता सम्बद्धैः विभिन्न क्रियाकलापैः संवलितस्य संस्कृत साप्ताहिकी कार्यक्रमस्य अभिनवम् अंकमेकमादाय स्वीय सहयोगिभिः सह पुनः उपस्थिता कार्यक्रमस्य उद्घोषिका इयमहं लता। सुजनान् नमस्करोमि। आयान्तु तावत् सुभाषितेन कार्यक्रमस्य प्रारम्भं कुर्मः। सुभाषितं गायति डॉक्टर रूपलाल शर्मा। केयूरान विभूषयन्ति पुरुषम् हारान चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमम् नालङ्कृतो मूर्धजा वाण्येका समलङ्करोति पुरुषम् या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततम् वाग्भूषणं भूषणम् वाग्भूषणं भूषणम्। अर्थात बाजूबंद, चंद्रमा के समान मोतियों के हार, स्नान, चंदन आदि के लेपन, फूलों के श्रृंगार और संवारे हुए बालों से पुरुष की शोभा नहीं होती। पुरुष की शोभा केवल संस्कृत अर्थात संस्कार की हुई वाणी से ही होती है, क्योंकि कालक्रम से सभी आभूषण नष्ट हो जाते हैं, परंतु वाणी रूपी भूषण ही सदैव रहता है। श्रोतारः साम्प्रतं प्रसंगं प्रस्तौति नरेन्द्र दत्त सीमवालः। पशूनापतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं स्मरामि स्मरारिम्। महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्यङ्गभूषं विरूपाक्षमिन्द्वर्कवह्नि त्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम्। संस्कृत समुपासकाः श्रोतृवृन्दाः साम्प्रतं साप्ताहिक वार्ताः संकलय्य प्रस्तौति डॉक्टर सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्र मोदिना आगामिषु उत्सवेषु कोविड महामार्याः सन्दर्भे आवश्यक दिङ्निर्देशान् अनुपालनार्थं जनाः अध्यर्थिताः। देशस्य सर्वेषु अन्ताराष्ट्रिय विमानपत्तनेषु यात्रिणां कोविड परीक्षणम् आवश्यकं भविष्यति। रक्षा विक्रय परिषदा DAC इत्यनेन सशस्त्र बलैः भारतीय तटरक्षक बलैश्च 84,300 कोटि रूप्यकात्मक विक्रय प्रस्तावाः अनुमोदिताः सन्ति। संसदः शीतकालीन सत्रं निर्धारित समयात् 6 दिवस पूर्वमेव अनिश्चितकालाय स्थगितमस्ति। भारतीय मल्लयुद्ध तारिका पंघलवर्या प्रवर्तमान वर्षाय संयुक्त राष्ट्र मल्लयुद्ध पदकेन विभूषयिष्यति। अमेरिकादेशः क्रिसमस दिवसात् पूर्वमेव भीषण हिमपात, तापमान अपचयनाच्च 2,000 वैमानिक यात्राः तत्र स्थगिताः सन्ति। श्रोतृवृन्दाः साक्षात्कारस्य एतस्मिन् क्रमे अद्य विशिष्ट संवादाय अस्माभिः सह समुपस्थितः अस्ति महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिष विभागे ज्योतिषाचार्यः प्रोफेसर नवीनः शर्मा। भवता सह संवादं साधयति सुरेश चन्द्र शर्मा।
कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूमास्ते संगोस्व कर्मणि। प्रियाः ज्ञान विज्ञान संपूरिताः श्रोतृवर्याः श्रीमद्भगवद्गीतायां ख्यापितः सुमहत्कर्म विषयः अद्य अस्माकं साक्षात्कार प्रभागस्य मुख्याधार विषयः। एतस्मिन् क्रमे अद्य आकाशवाण्यां संवादाय अस्माभिः सह समुपस्थिताः सन्ति हरियाणायाः कैथलस्थस्य महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिष विभागस्य ज्योतिषाचार्याः प्रोफेसर नवीन शर्मा महाभागाः। अन्ताराष्ट्रिय ज्योतिषानुसन्धानानुभवयुतानां नवीन शर्मा वर्याणाम् आकाशवाण्यां हर्षातिरेकवचोभिः हार्दिकम् अभिनन्दनं स्वागतं च। सर्वेभ्यः नमो नमः। आकाशवाण्याः सर्वेषां कार्यकर्तॄणां हार्दिकम् अभिनन्दनं। येषां सहयोगेन संस्कृतसमाचाराः आकाशवाणी माध्यमेन प्रसारयन्ते। कार्यक्रमेऽस्मिन् समुपस्थितानां डॉक्टर सुरेश शर्मणामपि अभिनन्दनं करोमि। आचार्यवर्याः संवादस्य प्रथमे अंशे प्रश्नः यत् कर्म विना जीवनस्य किमपि लक्ष्यं न सिद्ध्यति। अतः वयं पश्यामः यत् कर्म जीवनस्य मूलम्। अतः किं नाम कर्म इति ज्ञातुमिच्छामः। सुकर्मणा व्यक्तेः पूर्णं संतुलितः च विकासो भवति। गृहे परिवारे च सुखमय वातावरणस्य निर्माणं जायते, येन अस्माकं परिवारः देशः सुदृढः समृद्धश्च भवति। राष्ट्रस्य प्रगत्यर्थम् आर्थिक सम्पन्नतां प्राप्त्यर्थं च आवश्यकं भवति यत् सुकर्मणः नूतनावसराः उत्पादनीयाः, येन अस्माकम् अर्थव्यवस्थायाः समाजस्य च विकासो भवेत्। मानवजीवनस्य प्रत्येकस्मिन् क्षेत्रे कर्मणः महत् योगदानं वर्तते। कर्म विना धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टयमपि न सम्भवति। महोदयाः, भवद्भिः साधु ख्यापिता कर्म परिभाषा। आचार्याः कर्म कतिविधम् इत्यस्मिन् विषये अपि शास्त्रवचनम् उपस्थापयन्तु। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति द्विविधं भेदत्वेन जायते। प्राक्तन कर्मणोऽपि वयं विभागद्वयं कर्तुं शक्नुमः, संचित कर्म प्रारब्ध कर्म चेति। एवं प्रकारेण ज्योतिषमर्मज्ञैः जन्मजन्मान्तरेषु अर्जितानां कर्मणां मुख्यरूपेण त्रयो भेदाः स्वीकृताः। क्रियमाण कर्म, संचित कर्म, प्रारब्ध कर्म च। प्रप्रथमं क्रियमाण कर्म। वर्तमान जीवने मानवः स्वेच्छानां पूर्त्यर्थं निरन्तररूपेण प्रयत्नशीलो भवति। वर्तमान जीवने वयं यानि कर्माणि कुर्मः तानि सर्वाणि क्रियमाण कर्माणि कथ्यन्ते। पुनश्च संचित कर्म। क्रियमाण कर्मभिः यः अनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। अनेन प्रकारेण अनेकेषु जन्मसु कृताः शुभाशुभकर्मणां संस्कारः मनसि संग्रहीताः जायन्ते, येन मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं संग्रहः संचित कर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः संचित कर्मेभ्यः अल्पांशभोगस्य कारणेन प्राप्यते। पुनश्च तृतीये प्रारब्ध कर्म। पूर्वजन्मनि अस्माभिः कृतसञ्चित कर्मणां यः कर्मफलांशः न भोक्तः तस्य भोगार्थं जीवेन प्राणिना वा नवीन शरीरधारणं क्रियते, यतो हि नवशरीरधारणं विना एतेषां भोगं न कर्तुं शक्यते। अयमेव फलांशः प्रारब्ध कर्मेति उच्यते। अनेन प्रकारेण क्रियमाण कर्मभिरेव संचित कर्म प्रारब्ध कर्म च निर्मीयेते। अतः मानवेन उभयकर्मणोः चिन्तां न कृत्वा क्रियमाण कर्मणः विषये एव चिन्तनीयम्। क्रियमाण कर्मेव सुष्ठुरूपेण करणीयम्, यस्मात् वर्तमानं भविष्यं च सकारात्मकम् उन्नतिदायकं च भविष्यतीति। पूर्वजन्मसु कृतपापकर्मणां परिणामस्वरूपं यानि सुखदुःखादीनि प्रारब्धरूपेण वर्तमान जीवने प्राप्यन्ते
तेषां व्यर्थस्य चिन्तनेन नास्ति कोऽपि लाभः। अतः सञ्चितकर्मणः प्रारब्धरूपेण फलभोगेव सहस्ररूपेण स्वीकरणीयः। एवञ्च क्रियमाणकर्मणां सुष्ठुरीत्या उत्तमकर्मभिः परिष्कारैव मानवाय हितकरं भवति। मानवः क्रियमाणकर्मसु एव स्वतन्त्रो अस्ति, यस्य सः लाभ प्राप्तुं शक्नोति। सञ्चित प्रारब्धकर्मणोः प्राणिनः मानवस्य वा अधिकारो न भवति। अतः उभयोः विषये चिन्ता न करणीया, अपितु क्रियमाणस्य विषये एव सकारात्मकरूपेण चिन्तनीयम्। महोदयाः, कृपया कर्म सिद्धान्तस्य इतोपि गहन दृष्टिं स्पष्टीकुर्वन्तु। कर्म सिद्धान्तानुसारं कर्म विना किमपि फलं नैव प्राप्यते। मानवेन कृतशुभाशुभकर्मणां फलानि इह जन्मनि पुनर्जन्मनि वा अवश्यमेव भोग्यानि भवन्ति। गीतानुसारं शुभाशुभकर्मणः चयनस्य अधिकारः मानवस्य एव वर्तते। अतः कर्मानुसारमेव शुभाशुभानि फलानि अपि प्राप्यन्ते। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तनकर्म क्रियमाणकर्मेति भेदत्वेन सञ्जायते। अत्र प्राक्तनकर्मणो अपि भागद्वयं भवति। सञ्चितकर्म प्रारब्धकर्म चेति। क्रियमाणकर्मभिरेव सञ्चितकर्म प्रारब्धकर्म च निर्मीयते। अतः मानवेन क्रियमाणकर्मणां विषये एव चिन्तनीयम्। यतोहि क्रियमाणकर्मभिः योऽनुभवः प्राप्यते, सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। एवं प्रकारेण अनेकेषु जन्मसु कृतानां शुभाशुभकर्मणां संस्काराः मनसि सङ्गृहीताः जायन्ते। यैः मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं सङ्ग्रह सञ्चितकर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः सञ्चितकर्मेभ्यः अल्पांशभोगस्य कारणेन एव प्राप्यते। आचार्यवर्याः कर्मणः वैशिष्ट्यं प्रतिपादयन् कर्म विषये इतोपि स्पष्टीक्रियतां यत् मानवेन कथं कर्म करणीयम्। प्रतिपादयन् कर्म विषये इतोपि स्पष्टीक्रियतां यत् मानवेन कथं कर्म करणीयम्। अस्माभिः सर्वदैव ध्यातव्यम् यत् भाग्यस्य अपेक्षया कर्मणः महत्त्वम् अधिकं वर्तते। कर्म तु मानवस्य हस्ते अस्ति, परन्तु भाग्यं कदा प्रस्फुटितं भविष्यति इति न जाने। अतः कदापि भाग्यस्य प्रतीक्षा न करणीया। सर्वदैव पूर्णमनोयोगेन कर्म करणीयम्। जीवनस्य उन्नतिः भाग्यस्य प्रतीक्षया न, अपितु कर्मणैव सम्भवति। वारं वारं कर्मणा साफल्यम् अवश्यमेव प्राप्यते। अतीव शीघ्रतायां कदापि किमपि कर्म न करणीयम्। यतोहि शास्त्रेषु उक्तमस्ति यत् सहसा विदधीत् न क्रियां विवेकः परमापदां पदम्। शास्त्रवचनं वर्तते यत् यः जनः मित्रैः आप्तपुरुषैः वा परामर्शं स्वीकृत्य स्वबुद्धया विचारं कृत्वा कर्म करोति, स लक्ष्म्याः यशसः वा पात्रं भवति। कर्मणा तु स्वयमेव विधाता अपि आबद्धो भवति। आचार्यवर्याः नवीन शर्मा महाभागाः कर्म विषये येन प्रकारेण सम्यक् ख्यापितवान् तेन वयम् अस्माकं श्रोतृवर्याश्च धन्याः। आचार्यवर्याणाम् एतस्मै संवादाय पौनः पुन्येन आकाशवाणी पक्षतः हार्दाः धन्यवादाः, सादरं प्रणामाः। पुनरेकवारम् आकाशवाण्याः सर्वेषां कार्यकर्तॄणां प्रबन्धसमिते सदस्यानां विशेषतः डॉ सुरेश शर्मणां हार्दिकं धन्यवादं करोमि यत् अस्मिन् परिचय कार्यक्रमे माम् आहूतवान्। नमो नमः। श्रोतृजनाः, साम्प्रतं संस्कृतसमुपासकैः देशे विदेशेषु च प्रवर्तमानाः गतिविधयः प्रस्तोष्यन्ते। प्रस्तुतकर्ता अस्ति पुरुषोत्तम शर्मा। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य भारतीय सांस्कृतिक संबंध परिषदः च संयुक्त तत्वावधाने त्रिदिवसीया राष्ट्रिय संगोष्ठी आयोजिता। सोमवासरात् बुधवासरं यावत्
सम्पन्नायां संगोष्ठ्यां वाचस्पति मिश्रस्य व्यक्तित्वं कृतित्वं चेति विषये विद्वद्भिः विस्तृता चर्चा कृता। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्रीरणवीर परिसरे ऐषमः रूपक महोत्सवः आयोजयिष्यते। आगामिने बुधवासरे आयोजयिष्यमाणे रूपक महोत्सवे भवभूति विरचितम् उत्तररामचरितं रूपकं द्रष्टुं शक्यते। तिरुपति स्थितस्य राष्ट्रिय संस्कृत विश्वविद्यालयस्य धर्मशास्त्राध्यापकः डॉ सीतांशुभूषण पंडा गुरुवासरे हृदयाघातेन दिवंगतः। तस्य निधनेन संस्कृत जगतः क्षतिः जाता। दिवंगतात्मने शान्तये वयं प्रार्थयामः। सुधियः श्रोतारः, इदानीं बालवल्लरी इत्याख्ये प्रभागे डॉक्टर साधना शर्मा श्रावयति एकां शिक्षाप्रदां बालकथाम्। बालः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति चटका पिपीलिका च। एकः तडागः आसीत्। तडागस्य तीरे एकः विशालः वृक्षः आसीत्। वृक्षे एका चटका वसति स्म। सा एकदा वृक्षस्य शाखायाम् उपविशति स्म। तदा एका पिपीलिका शाखातः जलाशये पतति। चटका पिपीलिकां पश्यति। चटकायाः हृदयं करुणया द्रवति। सा अकस्मात् जले पर्णानि क्षिपति। तत् पर्णं पिपीलिकायाः समीपं पतति। सा पिपीलिका तत् पर्णम् आश्रयति। तेन पर्णेन जलाशयस्य तीरे आगच्छति। पर्णात् मुक्ता पिपीलिका चटकायै धन्यवादान् यच्छति। अनन्तरं सैव चटका एकदा वृक्षस्य शाखायाम् उपविशति स्म। तदा एकः क्रूरः व्याधः तडागस्य तीरम् आगच्छति। चटकां च पश्यति। चटकायाः वधाय सः तुणीरात् बाणमुद्धरति। तदा पिपीलिका व्याधं दशति। अनेन चटकायाः रक्षा भवति। चटका पिपीलिकायै धन्यवादान् वदति। दृष्टः खलु वत्स? कृतज्ञा पिपीलिका चटकायाः रक्षां करोति। श्रोतारः, कार्यक्रमस्य अग्रिमे क्रमे एकं भारतं श्रेष्ठं भारतम् इत्याख्यः भागः प्रस्तूयते। तर्हि मुदितावेतालेन भाषात्रये पञ्चवाक्यानि श्रूयन्ताम्। प्रथमं वाक्यमस्ति अशोकस्तम्भः भारतस्य राष्ट्रीय चिह्नम् अस्ति। पहला वाक्य है अशोक स्तंभ भारत का राष्ट्रीय चिन्ह है। मराठी में अशोक स्तंभ भारताचे राष्ट्रीय चिन्ह आहे। द्वितीयं वाक्यमस्ति इदं चिह्नम् अशोकस्य सिंहस्तंभस्य अनुकृतिः वर्तते। दूसरा वाक्य है यह चिन्ह अशोक के सिंह स्तंभ की अनुकृति है। मराठी में हे चिन्ह अशोकाच्या सिंहस्तंभाची अनुकृति आहे। तृतीयं वाक्यमस्ति अशोकस्य सिंहस्तंभः सारनाथ स्थिते संग्रहालये सुरक्षितः अस्ति। तीसरा वाक्य है अशोक स्तंभ सारनाथ स्थित संग्रहालय में सुरक्षित है। मराठी में अशोकाचा सिंहस्तंभ सारनाथ येथील संग्रहालयात सुरक्षित ठेवलेला आहे। चतुर्थं वाक्यमस्ति मूलस्तंभस्य शीर्षे चत्वारः सिंहाः सन्ति। चौथा वाक्य है मूल स्तंभ के शीर्ष पर 4 सिंह है। मराठी में मूल स्तंभाच्या शीर्ष भागावर 4 सिंह आहेत। पंचमं वाक्यमस्ति मुण्डकोपनिषदः सत्यमेव जयते वाक्यम अपि अत्र लिखितम् अस्ति। पांचवा वाक्य है मुण्डकोपनिषद का सत्यमेव जयते वाक्य भी यहाँ लिखा गया है। मराठी में मुण्डकोपनिषदचे सत्यमेव जयते हे वाक्य पण इथे लिहिलेले आहे। धन्यवादाः। श्रोतारः, साम्प्रतं डिसेम्बर मासस्य तृतीये सप्ताहे इतिहासे घटितानां घटनानां विवरणम् अत्र प्रस्तोष्यते। श्रूयन्ताम्। डिसेम्बर मासस्य 23 दिनाङ्के सम्पूर्णेऽपि भारते राष्ट्रिय कृषक दिवसः परिपाल्यते। भारतस्य पंचम प्रधानमन्त्रिणः अथ कृषकाणाम् आदर्शस्य चौधरी चरण सिंहस्य जयन्त्यवसरे प्रतिवर्षम् अयं विशेष कृषक दिवसः परिपाल्यते। कृषक दिवसायोजनस्य उद्देश्यं कृषकाणां योगदानस्य अनुशंसनम् अस्ति। श्रोतारः, साम्प्रतं कार्यक्रमस्य समापनवेला समागता अस्ति। कार्यक्रमस्य विषये भवतां प्रतिक्रियाः अस्माभिः प्रतीक्ष्यन्ते। स्वीय प्रतिक्रियाः प्रेषणाय अस्माकं ईमेल सङ्केतं सन्धारयन्तु। अस्माकं ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी@gmail.com। नमो नमः।